श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 30 सर्गः। रामभरतसमागमः। श्रुत्वा तु परमानन्दम् भरतः सत्यविक्रमः हृष्टम् आज्ञापयामास शत्रुघ्नं परवीरः। दैवतानि च सर्वाणि चैत्यानि नगरस्य च सुगन्धमाल्यैर्वादित्रैः अर्चन्तु शुचयो नराः। सूताः स्तुतिपुराणज्ञाः सर्वे वैताళिकास्तथा सर्वे वादित्रकुशलाः गणिकाश्चापि संघशः अभिनिर्यान्तु रामस्य द्रष्टुं शशिनिभं मुखम्। भरतस्य वचः श्रुत्वा शत्रुघ्नः परवीरः विष्टिरनेकसहस्राः चोदयामास वीर्यवान्। समीकुरुत निम्नानि विषमाणि समानि च स्थलानि च निरस्यन्तां नन्दिग्रामादितः परम्। सिञ्चन्तु पृथिवीं कृत्स्नां हिमशीतेन वारिणा ततोऽभ्यवकिरं त्वन्ये लाजैः पुष्पैश्च सर्वशः। समुच्छ्रितपताकास्तु रथ्याः पुरवरोत्तमे शोभयन्तु च वेश्मानि सूर्यस्योदयनं प्रति। स्रग्दामभिर्मुक्तपुष्पैः सुगन्धैः पञ्चवर्णकैः राजमार्गम् असम्बाधं किरन्तु शतसो नराः। राजदारास्तथा मात्याः सैन्याः सेनागणाङ्गनाः ब्राह्मणाश्च सराजन्याः श्रेणीमुख्यास्तथा गणाः। धृष्टिर्जयन्तो विजयः सिद्धार्थो ह्यर्थसाधकः अशोको मन्त्रपालश्च सुमन्त्रश्चापि निर्ययुः। मत्तैर्नागसहस्रैश्च शातकुम्भविभूषितैः अपरे हेमकक्ष्याभिः सगजाभिः करेणुभिः निर्ययुस्तुरगाक्रान्तैः रथैश्च सुमहारथाः। शक्त्युष्टिप्रासहस्तानां सध्वजानां पताकिनां तुरगाणां सहस्रैश्च मुख्यैर्मुख्यनरान्वितैः पदातीनां सहस्रैश्च वीराः परिवृता ययुः। ततो यानान्युपारूढाः सर्वा दशरथस्त्रियः कौसल्यां प्रमुखे कृत्वा सुमित्रां चापि निर्ययुः। कैकेय्या सहिताः सर्वाः नन्दिग्रामम् उपागमन्। कृत्स्नं च नगरं तत्तु नन्दिग्रामम् उपागमत् अश्वानां खुरशब्देन रथनेमिस्वनेन च शङ्खदुन्दुभिनादेन सञ्चचालेव मेदिनी। द्विजातिमुख्यैर्धर्मात्मा
श्रेणीमुख्यैः सनैगमैः माल्यमोदकहस्तैश्च मन्त्रिभिर्भरतो वृतः शङ्खभेरीनिनादैश्च वन्दिभिश्चाभिवन्दितः आर्यपादौ गृहीत्वा तु शिरसा धर्मकोविदः पाण्डुरं छत्रमादाय शुक्लमाल्योपशोभितं शुक्ले च वालौ व्यजने राजार्हे हेमभूषिते उपवासकृशो दीनः क्षीरकृष्णाजिनाम्बरः भ्रातुरागमनं श्रुत्वा तत्पूर्वं हर्षमागतः प्रत्युद्ययौ ततो रामं महात्मा सचिवैः सह समीक्ष्य भरतो वाक्यम् उवाच पवनात्मजम् कच्चिन्न खलु कापेयी सेव्यते चलचित्तता न हि पश्यामि काकुत्स्थम् राममार्यं परन्तपम् कच्चिन्न खलु दृश्यन्ते वानराः कामरूपिणः अथैव मुक्ते वचने हनुमान् इदमब्रवीत् अर्थं विज्ञापयन्नेव भरतं सत्यविक्रमम् सदा फलान् कुसुमितान् वृक्षान् प्राप्य मधुस्रवान् भरद्वाजप्रसादेन मत्तभ्रमरनादितान् तस्य चैष वरो दत्तः वासवेन परन्तप ससैन्यस्य तथातिथ्यं कृतं सर्वगुणान्वितम् निस्वनः श्रूयते भीमः प्रहृष्टानां वनौकसां मन्ये वानरसेना सा नदीं तरति गोमतीम् रजोवर्षं समुद्भूतं पश्य वालुकिनीं प्रति मन्ये सालवनं रम्यं लोलयन्ति प्लवङ्गमाः तदेतद्दृश्यते दूरात् विमलं चन्द्रसन्निभं विमानं पुष्पकं दिव्यं मनसा ब्रह्मनिर्मितम् रावणं बान्धवैः सार्धं हत्वा लब्धं महात्मना तरुणादित्यसङ्काशं विमानं रामवाहनम् धनदस्य प्रसादेन दिव्यमेतन्मनोजवम् एतस्मिन् भ्रातरौ वीरौ वैदेह्या सह राघवौ सुग्रीवश्च महातेजाः राक्षसश्च विभीषणः ततो हर्षसमुद्भूतः निस्वनो दिवमस्पृशत् स्त्रीबालयुववृद्धानां रामोऽयमिति कीर्तिते रथकुञ्जरवाजिभ्यः तेऽवतीर्यमहीं गताः ददृशुस्तं विमानस्थं नराः सोममिवाम्बरे प्राञ्जलिर्भरतो भूत्वा प्रहृष्टो राघवोन्मुखः स्वागतेन यथार्थेन ततो रामम् अपूजयत् मनसा ब्रह्मणा सृष्टे विमाने भरताग्रजः रराज पृथुदीर्घाक्षः वज्रपाणिरिवापरः
ततो विमानाग्रगतं भरतो भ्रातरं तदा ववन्दे प्रयतो रामं मेरुस्थमिव भास्करम् ततो रामाभ्यनुज्ञातं तद्विमानम् अनुत्तमं हंसयुक्तं महावेगं निष्पपातमहीतले आरोपितो विमानं तत् भरतः सत्यविक्रमः रामम् आसाद्य मुदितः पुनरेवाभ्यवादयत् तं समुत्थाप्य काकुत्स्थः चिरस्याक्षिपथं गतम् अङ्के भरतमारोप्य मुदितः परिशस्वजे ततो लक्ष्मणमासाद्य वैदेहीं चाभ्यवादयतु अभिवाद्य ततः प्रीतः भरतो नाम चाब्रवीत् सुग्रीवं कैकयीपुत्रः जाम्बवन्तं तथाङ्गदं मैन्दं च द्विविधं नीलं वृषभं परिशस्वजे सुषेणं च नलं चैव गवाक्षं गन्धमादनं शरभं पनसं चैव भरतः परिशस्वजे ते कृत्वा मानुषं रूपं वानराः कामरूपिणः कुशलं पर्यपृच्छंस्ते प्रहृष्टा भरतं तदा अथाब्रवीद्राजपुत्रः सुग्रीवं वानरर्षभं परिष्वज्य महातेजाः भरतो धर्मिणां वरः त्वमस्माकं चतुर्णां तु भ्राता सुग्रीवा पञ्चमः सौहृदाज्जायते मित्रम् उपकारोरिलक्षणम् विभीषणं च भरतः सान्त्ववाक्यम् अथाब्रवीत् दिष्ट्या त्वया सहायेन कृतं कर्म सुदुष्करम् शत्रुघ्नश्च तदा रामम् अभिवाद्य स लक्ष्मणं सीतायाश्चरणौ पश्चात् विनयादभ्यवादयत् रामो मातरमासाद्य विषण्णां शोककर्षितां जग्राह प्रणतः पादौ मनो मातुः प्रसादयन् अभिवाद्य सुमित्राञ्च कैकेयीञ्च यशस्विनीं समातृश्च ततः सर्वाः पुरोहितमुपागतम् स्वागतं ते महाबाहो कौसल्यानन्दवर्धन इति प्राञ्जलयः सर्वे नागराराममब्रुवन् तान्यञ्जलिसहस्राणि प्रगृहीतानि नागरैः व्याकोशानीव पद्मानि ददर्श भरताग्रजः पादुके ते तु रामस्य गृहीत्वा भरतः स्वयं चरणाभ्यां नरेन्द्रस्य योजयामास धर्मवित् अब्रवीच्च तदा रामं भरतः सकृताञ्जलिः एतत् ते रक्षितं राजन् राज्यं निर्यातितं मया अद्य जन्म कृतार्थं मे संवृत्तश्च मनोरथः यत्
त्वां पश्यामि राजानम् अयोध्यां पुनरागतम् अवेक्षतां भवान् कोशं कोष्ठागारं पुरं बलं भवतस्तेजसा सर्वं कृतं दशगुणं मया। तथा ब्रुवाणं भरतं दृष्ट्वा तं भ्रातृवत्सलं मुमुचुर्वानरा बाष्पं राक्षसश्च विभीषणः। ततः प्रहर्षाद् भरतम् अङ्कमारोप्य राघवः ययौ तेन विमानेन ससैन्यो भरताश्रमम्। भरताश्रममासाद्य ससैन्यो राघवस्तदा अवतीर्य विमानाग्रात् अवतस्थे महीतले। अब्रवीच्च तदा रामः तद्विमानम् अनुत्तमम् वह वैश्रवणं देवम् अनुजानामि गम्यताम्। ततो रामाभ्यनुज्ञातम् तद्विमानम् अनुत्तमम् उत्तरां दिशमागम्य जगामधनदालयम्। पुरोहितस्यात्मसमस्य राघवः बृहस्पतेः शक्र इवामराधिपः निपीड्य पादौ पृथगासने शुभे सहैव तेनोपविवेश राघवः। इति आर्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 30 सर्गः।